दशकं 58 त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथनसविलम्बे धेनव स्वैरचाराः तृणकुतुकनिविष्टाः दूरदूरं चरन्त्यः किमपि विपिनमैषे काक्यमीशां बभूवुः अनधिगतनिधाघ क्रौर्यवृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णाः ऊष्मलग्रीष्मताप प्रसरविसरदम्भ स्याकुलास्तम्भमापुः तदनु सहसहायैः दूरमन्विष्य शौर्ये गलितसरणिमुञ्जारण्यसञ्जातखेदम् पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवतिः सर्वतोऽग्निर्जझुम्भे सकलहरितिदीप्ते घोरभाङ्कारभीमे शिखिनि विहितमार्गाः अर्धदग्धा इवार्ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगताः स्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृश्यमिति तव वाचा मीलिताक्षेषु तेषु क्वनु दवदहनोऽसौ कुत्र मुञ्जाटवीसा सपदि ववृतिरेते हन्तभाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचर पाटलादि प्रसवनिकरमात्र ग्राह्यगर्मानुभावे त्वयि विमुखमिवोच्चैः तापभारं वहन्तं तव भजनवदन्तः पङ्कमुच्चोषयन्तं तव भुजवदुदञ्चद भूरि तेजप्रवाहं तपसमयमनैषीः यामुनेषु स्थलेषु तदनु जलदजालैः त्वद्वपुस्तुल्यभाभिः विकसधमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी विनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेका काकुबे स्तोत्रकारी स्फुटकुटजगदम्ब स्तोमपुष्पाञ्जलिञ्च प्रविददनुभेजे देवगोवर्धनोऽसौ अत शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।